नमस्तुभ्यं देवप्रणतजनकारुण्यजलधे विधेहि स्वीये मय्य विदुषि दयालेशमनिशम् क्षमस्व स्वामिन्मे सकलमपराधं रघुपते न सन्त्याज्यो राज्ञे पितृभिरपराध्यन्नपि शिशुः पिता मे माता मे गुरुरपि च मे बन्धुरपि मे सखा मे स्वामी मे सकलमपि मे त्वं रघुपते त्वदन्यं नो जाने तव चरणपाथो जशपथः त्वमन्तः साक्षी सन्नखिलमपि जानासि भगवन् भवन्तं गायन्ति स्फुटमकुटिलार्थोपनिषदः जगत् सर्वं व्याप्य स्थितमनिशमन्तर्बहिरपि अपि विरहतः तव को वा जगति प्रभवते कुतस्त्वम् केन्द्रत्वम्